अथ द्विपञ्चाशत् सर्गः। अथ तान् अब्रवीत् सर्वान् विश्रान्तान् हरियूथपान्। इदं वचनमेकाग्रा तापसी धर्मचारिणी। वानराय दिवः खेदः प्रणष्टः फलभक्षणात्। यदि चैतन्मया श्राव्यम् श्रोतुमिच्छामि ताम् कथाम्। तस्यास्तद्वचनम् श्रुत्वा हनुमान् मारुतात्मजः आर्जवेन यथा तत्त्व माख्यातुमुपचक्रमे। राजा सर्वस्य लोकस्य महेन्द्रवरुणोपमः रामो दाशरथिः श्रीमान् प्रविष्टो दण्डकावनम्। लक्ष्मणेन सह भ्रात्रा वैदेह्या सह भार्यया। तस्य भार्या जनस्थानात् रावणेन हृता बलात्। वीरस्तस्य सखाराज्ञः सुग्रीवो नाम वानरः राजा वानरमुख्यानाम् येन प्रस्थापिता वयम्। अगस्त्यचरितामाशाम् दक्षिणाम् यमरक्षिताम् सहैभिर्वानरैर्मुख्यै रङ्गदप्रमुखैर्वयम्। रावणम् सहिताः सर्वे राक्षसम् कामरूपिणम् सीतया सह वैदेह्या मार्गध्वमिति चोदिताः। विचित्य तु वनम् सर्वम् समुद्रम् दक्षिणाम् दिशम्। वयम् बुभुक्षिताः सर्वे वृक्षमूलमुपाश्रिताः। विवर्णवदनाः सर्वे ध्यानपरायणाः नाधिगच्छामहे पारम् मग्नाश्चिन्तामहार्णवे। चारयन्तस्ततश्चक्षुर्दृष्टवन्तो महद्विलम्। लतापादपसञ्छन्नम् तिमिरेण समावृतम्। अस्माद्धंसाजलक्लिन्नाः पक्षैः सलिलरेणुभिः कुरराः सारसाश्चैव निष्पतन्ति पतत्रिणः। साध्वत्र प्रविशामेति मया तूक्ताः प्लवङ्गमाः। तेषामपि हि सर्वेषामनुमानमुपागतम्। अस्मिन्निपतिताः सर्वे व्यथकार्यत्वरान्विताः। ततो गाढम् निपतिता गृह्यहस्तैः परस्परम्। इदम् प्रविष्टाः सहसा बिलन्तिमिरसंवृतम्। एतन्नः कार्यमेतेन कृत्येन वयमागताः। त्वम् चैवोपगताः सर्वे परिद्यूना बुभुक्षिताः। आतिथ्यधर्मदत्तानि मूलानि च फलानि च। अस्माभिरुपयुक्तानि बुभुक्षाः परिपीडितैः। यत्त्वया रक्षिता सर्वे म्रियमाणा बुभुक्षया। ब्रूहि प्रत्युपकारार्थम् किं ते कुर्वन्तु वानराः। एवमुक्ता तु सर्वज्ञा वानरैस्तैः स्वयं प्रभा। प्रत्युवाच ततः सर्वा निदम् वानरयूथपान्। सर्वेषाम् परितुष्टास्मि वानराणाम् तरस्विनाम्। चरन्त्या मम धर्मेण
न कार्यमिह केनचित् एवमुक्तः शुभं वाक्यं तापस्याधर्मसंहितम्। उवाच हनुमान् वाक्यं तामनिन्दितलोचनां शरणं त्वां प्रपन्नास्मः सर्वे वै धर्मचारिणीम्। यः कृतः समयोऽस्मासु सुग्रीवेण महात्मना स तु कालो व्यतिक्रान्तो विलेच परिवर्तताम्। सा त्वमस्माद्विलादस्मानुत्तारयितुमर्हसि तस्मात् सुग्रीववचनादतिक्रान्तान् गतायुषः। त्रातुमर्हसि नः सर्वान् सुग्रीवभयशङ्कितान्। महच्च कार्यमस्माभिः कर्तव्यं धर्मचारिणि। तच्चापि न कृतं कार्य स्माभिरिह वासिभिः। तच्चापि न कृतं कार्यमस्माभिरिह वासिभिः। एवमुक्ता हनुमता तापसी वाक्यमब्रवीत्। जीवता दुष्करं मन्ये प्रविष्टेन निवर्तितुं तपसः सुप्रभावेण नियमोपार्जितेन च। सर्वानेव बिलादस्मात् तारयिष्यामि वानरान्। निमीलयत चक्षूंषि सर्वे वानरपुङ्गवाः। न हि निष्क्रमितुं शक्य मनिमीलितलोचनैः। ततो निमीलिताः सर्वे सुकुमाराङ्गुलैः करैः। सहसापि दधुर्दृष्टिं हृष्टागमनकाङ्क्षया। वानरास्तु महात्मानो हस्तरुद्धमुखास्तदा। निमेषान्तरमात्रेण बिलादुत्तारितास्तया। उवाच सर्वांस्तांस्तत्र तापसी धर्मचारिणी। निःश्रितान् विषमात्तस्मात् समाश्वास्येदमब्रवीत्। एष विन्ध्यो गिरिः श्रीमान् नानाद्रुमलतायुतः। एष प्रश्रवणः शैलः सागरोऽयं महोदधि। स्वस्ति वोऽस्तु गमिष्यामि भवनं वानरर्षभाः। इत्युक्त्वा तद्बिलं श्रीमत् प्रविवेश स्वयं प्रभा। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे द्विपञ्चाशः सर्गः।